शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये व्यासं वसिष्ठनक्तारं सिक्ते पौत्रमकल्मषं वरासरात्मजं वन्दे सुकतातं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वविष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ओं नमो विष्णवे प्रभविष्णवे श्रीवैशंपायनं वाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वसः युधिष्ठिरशान्तनवं पुनरेवाभ्यभाषत युधिष्ठिरं वाच किमेकं दैवतं लोके किं वाप्येकं परायणम् स्तुवन्तकङ्कमत्यन्तप्राप्नुयुर्मानवाः शुभम् को धर्मः सर्वधर्माणाम् भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात् श्रीभीष्मम् वाच जगत्प्रभुम् देवदेवम् अनन्तम् पुरुषोत्तमम् स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः तमेव चात्यया नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यञ्च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरम् लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखादिघो भवे ब्रह्मण्यं सर्वधर्मण्यं लोकानां कीर्तिवर्धनम् लोकनादं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्षा पुण्डरीकाक्षं स्तवैरत्यन्नरस्तदा परमं यो महत्तेज परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम् पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो व्ययपितः यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मञ्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नामसहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोऽनुष्टप्तता देवो भगवान् देवकी सुतः अमृतांशोद्भवो बीजं सिक्तिर्देवकीनन्दनः त्रिसामाहृदयं तस्याध्येविनियुज्यते विष्णुं विष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टप्छन्दः श्रीमहाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतांशोद्भवो भानुरिति बीजम् देवकीनन्दनस्रष्टेति शक्तिः उद्भवक्षोभणो देव इति परमो मन्त्रः सिंहभुन्नन्दकी चक्रीति कीलकम् सार्गदन्वा गदादरैत्यस्त्रम् रथाङ्गपाणिरक्ष्योऽभ्यैति नेत्रम् त्रिसामासामगः सामेति कवचम् आनन्दम् परभ्रग्नेति योनिः ऋतुः सुदर्शनकाल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णो प्रीत्यर्थे सहस्रनामजपे विनियोगः ध्यानम्।
क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकाना मालाकृत्तासनस्तस्फटिकमरणि भैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितै मुक्तपीयूषवर्षै आनन्दीना पुनियाधरिणलिनगदाशङ्कपाणिं कुन्दः भूपादौ यस्य नाभिवीदसुरशूलचन्द्रसौर्यौ च नेत्रे कर्णावास्या शिरौद्योमुखमहजिदहनो यस्य वास्तेयमद्भिः अन्तःस्वं यस्व विश्वं सुरनरकतघो भोगि गन्धर्वदेश्ये चित्रं रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि ओं नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिरुध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं गीतकौसेयवासं त्रिवस्साङ्कं कौस्तुभोर्भासिताङ्गम् पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सशङ्कचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहे क्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदस्याममायकाक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं त्रिवस्साङ्कितवक्षसम् रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये ॐ विश्वं विष्णुर्वशत्कारो भूतभव्यभवद्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययपुरुषस्साक्षी क्षेत्रज्ञो चर एव च योगो योगविधाम्नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवपुरुषोत्तमः सर्वसर्वशिवस्त्राणो भूताधिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभव प्रभुरीश्वरः स्वयंभू शम्भुरादित्या पुष्कराक्षो महस्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशापद्मनाभोमरप्रभुः विश्वकर्मा मनुस्त्वस्ता सविस्तस्सविरोध्रुवः अग्राह्यः शाश्वतकृष्णो लोहिताक्षाप्रदर्धनः प्रभूताशिकुद्धामा पवित्रं मङ्गलं परम् ईशानप्राणदो प्राणाधिष्ठश्रेष्ठप्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श्या कृतज्ञा कृतिरात्मवान् सुरेशशरणं शर्मा विश्वरेता प्रजाभवः अहः संवत्सरो व्याला प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरसिद्धा सिद्धिसर्वादिरच्युतः सुशाकतिरुष्णमेयात्मा सर्वयोगविनिष्कृतः वसुर्वसुमना सत्या सम्मात्मा सम्मितः समः अमोघपुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो भौसुरा बभ्रो विश्वयोगी शुचिस्रवाः अमृतः शाश्वतस्त्राणो वरारोहो महातपाः सर्वदः सर्वविद्वानो विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्तविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः
चतुरात्मा चतुर्व्यूहा चतुर्धंसा चतुर्भुजः राजिस्नर्थो यनम् भोक्ता सहिस्नर्जगदाधिजः अनघो विजयो येता विश्वयोनी पुनर्वसुः उपेन्द्रो वामनः प्रांसु अमो भर्सुचिरोज्झितः अतीन्द्रियोन्मात्रङ्गो धृतात्मा नियमो नियमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महासाहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य भूस्तीमानमेयात्मा महादृद मही श्वासो मही भर्ता श्रीनिवासस्तताङ्गतिः अनिरुद्धस्सुरानन्दो गोविन्दो गोविदाम्बतिः मरीतीर्थमनोहंसा सुवर्णो भुजगोत्तमः हिरण्यनाभस्तुतपा पद्मनाभप्रजापतिः अमृत्यो सर्वदृक्सिंहा सन्धाता स्कन्दिमान् स्थिरः अजो धर्मश्रणस्तास्ता विस्तृतात्मा सुरारिः गुरुर्गुरुतमोदामा सत्यसत्यपराक्रमः निमिषो निमिषस्वद्वी वाचस्पतिर्धारधीः अग्रणी ब्राह्मणी सीमा न्यायो नेता समीरणः सहस्रमूर्ता विश्वात्मा सहस्राक्ष सहस्रवात् आवर्तनो निवृतात्मा संवृतः संप्रमर्दनः अह संवर्ततो वह्नि अनिलो धरणीधरः सुप्रसादा प्रसन्नात्मा विश्वभुग्भिः सत्कर्ता सत्कृतः साधु जह्नुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टशिष्टकृत्युचिः सिद्धार्थ सिद्धसङ्कल्पा सिद्धिदः सिद्धिसाधनः वृषा हि वृषभो विष्णो वृषपर्वा वृषोदरः वर्धनो वर्धमानस्य विविक्तः स्तुतिसागरः सुबुधो दुर्धरो वाग्मी महेन्द्रो वसुधो वसुः नैकरूपो बृहद्रूपा सुविष्टप्रकाशनः ओजस्तेजो धृतिधरा प्रकाशात्मा प्रतापनः रुद्धस्पष्टाक्षरो मन्त्रा चन्द्रांशुर्भास्करद्युतिः अमृतांशोद्भवो भानु शशिबिन्दुः सुरेश्वरः औषधम् जगतस्तेतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाधा पवनः पावनो नलः कामः कामकृत्तान्ता कामः कामप्रदप्रभु युगादिकृत्युगावर्तो नैकमायो महासनः अदृश्यो व्यक्तरूपस्य सहस्रजितनन्तजित् इष्टो विशिष्टशिष्टेष्टा शिखण्डी नहुषोर्षः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रतितप्राणा प्राणदो वासवानुजः अपाम्यग्रदिष्टानामप्रमत्ता प्रतिष्ठितः स्कन्दस्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्वानु आदिदेवः पुरन्दरः अशोकस्तारणस्तारा स्थूलस्थौरिजनेश्वरः अनुकूलस्तावर्ता पद्मीबद्धनिभेक्षणः पद्मनाभोरविन्दाक्षा पद्मगर्भा शरीरभृत् महर्षिवृद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलस्तरभो भीमा समयज्ञो हरिहरि सर्वलक्षणलक्षिण्यो लक्ष्मीवांसमितिञ्जयः वृक्षरो रोहितो मातो हेतुर्धामोधरस्तः महीधरो महाभागो महापापविमर्दासना उद्भवक्षो गणो देव श्रीगर्भपरमेश्वरः करणम् कारणम् कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थाना संस्थानस्थानदो ध्रुवः परद्धि परमस्वस्ता पुस्ता पुस्ता सुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतान्त्रेष्टो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुषप्राण प्राणदप्रणवपृदुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरदोक्षजः ऋतुसुदर्शनकालाप परमेष्टीपरिग्रह उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावणस्ताणो प्रमाणम् बीजमव्ययम्
अर्धो नर्धो महाकोशो महाभोगो महादनः अनिर्वन्नस्तविस्तो भूधर्मयूपो महामुखः नक्षत्रनेमि नक्षत्रे क्षमः क्षामसमीहनः यज्ञयज्ञो महीयज्ञस्य कुरुतु सत्रांसताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृद् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनस्वसो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्स्नि रत्नगर्भोदनेश्वरः धर्मगुद्धर्मकृद्धर्मी सतसक्षरमक्षरम् अविज्ञाता सहस्रांशु विधाता कृतलक्षणः गभस्तनेमि स्वस्तस्ता सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यपुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो मृतपः सोमा पुरुजित्पुरुषत्तमः विनयोजय सत्यसन्धो दासार्वस्सात्वताम्बतिः जीवो विनयुता साक्षी मुकुन्दो मितविक्रमः अम्भो निद्रदन्तात्मा महो ददशोऽन्तकः अजो महर्षस्वाभाव्यो जिता मित्रप्रमोदनः आनन्दो नन्दनो नन्दा सत्यधर्मा त्रिविक्रमः महर्षिकपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदास्त्रिदशाध्यक्षो महाशृङ्गा कृतान्धकृद् महावराहो गोविन्द सुसेन कनकाङ्गदे गुह्यो गभीरो गहनो गुप्तचक्रगदाधर वेदास्वाङ्गो जितकृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनाः भगवान् भगवान् नन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः सुधन्वा कण्ठपरिशुद्धारुणो द्रविणप्रदः दिवि स्पृक्सर्वदृग्व्यासो वाचस्पतिरयोनिजः त्रिसामः सामगः साम निर्वाणं भेषजं विशक सन्न्यासकृत्यमस्सान्तो निष्ठशान्त्यपरायणो शुभाङ्गः शान्तिदस्रस्ता कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अणिवर्ति निवृतात्मा संक्षेप्ता क्षेमकृत्शिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमताम्बरः श्रीदः श्रीसः श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेया श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गसितानन्दो नन्दिर्ज्योतिर्गणेश्वरः विद्यात्मा विधेयात्मा सत्कीर्तिचन्न संशयः उदीर्णः सर्वतच्चक्षु अनीशः शाश्वतः स्थिरः भूषयो भूषणो भूति इष्टोकस्वकराशनः अच्युष्मानर्चितः कुम्भो विशुद्धात्मा विशोदनः अनिरुद्धो प्रतिरदा प्रज्युन्मोमितविक्रमः कालनेमिनिहावीरः सौरिस्सूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशा केशवा केशिहारिः कामदेवा कामपाला कामी कान्ता कृतागमः अनिर्देश्य भूविष्णुर्वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मकुरुद्ब्रह्म ब्रह्म ब्रह्मविवर्धनः ब्रह्मविब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजो महोरगः महाकरतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णा पूर्णहिता पुण्या पुण्यकीर्तिरमामया मनोजवस्तेतकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुरस्मनाहविः सद्गते सत्कृति सत्ता सद्भूति सत्परायणः सोरसेनो यदुश्रेष्ठ सन्निवासा सुयामुनः भूता वासो वासुदेवा सर्वासु निलयो नरः दर्पः दर्पदो दृप्तो दुर्धरोदापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिशतानः एकोनैकः स वा कं किं यत्तत् पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गधि वीरः विषमः शून्यो घृताशीलरचलच्चल अमानीमानदो माण्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधदो धन्या सत्यमेधाधराधरा तेजो वृषो धृतिधरा सर्वशस्त्रप्रदाम्बरः
प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्ति चतुर्बाहु चतुर्व्यूह चतुर्गतिः चतुरात्मा चतुर्भाव चतुर्वेद विवेकवात् समावर्तो निवृतात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिह सुभाङ्गो लोकसारङ्ग स्तुतन्दुस्तन्दुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवस्सुन्दरस्सुन्दरत्ननाभः सुलोचनः आर्को वाजसनशृङ्गे जयन्तः सर्वविज्ञै सुवर्णबिन्दुरक्षोभ्य सर्ववागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरकुन्द पर्जन्यपावनो निलः अमृतांशो मृतवपु सर्वज्ञो सर्वतोमुखः सुलभः सुव्रतः सिद्धा शत्रुजित् शत्रुदापनः न्यग्रो गोदुम्बरौ स्वस्ता चाणूरान्ध्रनिषूदनः सहस्रार्ति सप्तजिह्वा सप्तैधा सप्तवाहनः अमूर्तिरणगोचिञ्ज्यो भयकुद्भयनाशनः अनुबृहत्कृशूलो गुणभृण्निर्गुणो महान् अद्रुतस्वद्रुतस्वास्य प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगी सर्वकामदः आश्रमश्रवणक्षामा सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजित सर्वसहो नियन्ता नियमो यमः सत्यवान् सात्विक सत्य सत्यधर्मपरायण अभिप्राय प्रियारोहो प्रियकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योति सुरुचिर्वत भुग्विभु रविर्विलोचन सूर्य सवितार्विलोचन अनन्तो हुत भुग्भोक्ता सुखदो नैकदोऽग्रज अनिर्वण्णः सदामर्षि लोकादिस्थानमद्भुतः सनात्सनात्तनतमः कपिलः कपिरव्ययः स्वस्तिधः स्वस्ति कृस्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः आरौद्रौ कुण्डली चक्री विक्रमोर्जित शासन शब्दातिगा शब्दसः शशिरः सर्वरीकर अक्रोरप्रेषलो दक्षो दक्षिणक्षमिणाम्बरः विद्वत्तमो वेदभय पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृत्यो पुण्यो दुःस्वप्ननाशनः वीरः रक्षणस्सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीजतमन्युर्भयावः चतुरस्रो गभीरात्मा विदिशो व्याधिशो दिशः अनाधिर्भुर्भवो लक्ष्मी सुवीरो रुचिराङ्गदः जनो जनजन्माधि भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासा प्रजाग्रह ऊर्ध्वगसत्त्वधाचारा प्राणदः प्रणवः प्रणः प्रमाणं प्राणनिलय प्राणभृत्प्राणजीवनः तत्त्वं दत्त्वविवेकात्मा जन्म मृत्युजरातिगः भोर्भवस्वस्तुरुस्सारा सविता प्रपितापः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहन यज्ञभृत् यज्ञगुत् यज्ञी यज्ञभुक् यज्ञसाधनः यज्ञान्तगृत् यज्ञगुह्य अन्नमन्नादयेव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकीनन्दनस्रष्टा क्षितिसपापनाशनः शङ्खभृन्नन्दकी चक्री शारङ्गधन्वागदाधर कृदाङ्गपाणिरक्षोभ्य सर्वप्रहरणायुधः श्रीसर्वप्रहरणायुध ॐ नमीति वनमाली गदीर्ष्याङ्गी शङ्की चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवो विरक्षतु वनमाली गदीर्ष्याङ्गी शङ्की चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवो विरक्षतु वनमाली गदीर्ष्याङ्गी शङ्की चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवो विरक्षतु श्रीवासुदेवो विरक्षतु ॐ नमीति इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्याणामशेषेण प्रकीर्तितं य इदं शृणुया नित्यं यस्यापि परिकीर्तयेत् नाशुभं प्राज्ञया किञ्चित् सोमुत्रेह च मानव वेदान्तगो ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धस्य शूद्रा सुखवात्मीयात् धर्मादिप्राज्ञया धर्मामर्थार्जे चात्मजात्मजा कामाणवात्मीयात् कामे प्रजादिप्राज्ञात्मजा भक्तिमान्या सतोद्धाय श्रुतिसद्गसमानसा सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशत् प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च
अचलान्त्रियमाप्नोति श्रेय प्राप्नोति चिनुत्तमम् न भयं क्वचिदात्नोति वीर्यं तेजस्य विन्दति भवत्यरोगो धृतिमान् फलरूपगुणान्वितः रोगार्तो मुच्यते रोगाद् भद्दो मुच्येत बन्धनात् भयान्मुच्येत भेतस्सु मुच्येत आपन्नापदा दुर्गाण्यतरच्यासु पुरुषपुरुषोत्तमम् स्तवन्नामसहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्यो वासुदेवपरायण सर्वपापविशुद्धात्मा याति ब्रह्मसनातनम् न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते इमं स्तवमधीयाना श्रद्धा भक्ति समन्वितः युजेतात्मा सुखक्षान्ति श्रीधृतिस्कृतिकीर्तिभिः न क्रोधो न समाश्चर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्याणां भक्तानां पुरुषोत्तमे दौत्यचन्द्रार्कनक्षत्रं कन्धिशोभोर्वोः दधिः वासुदेवस्य वीरेण विधृतानि महात्मनः ससुरासुरगन्धर्वं सयक्षोरगराक्षसं जगद्वशे वर्ततेजं कृष्णस्य सचराचरम् इन्द्रियाणि मनो बुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहु क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानमाचार प्रथमं परिकल्पते आचार प्रभो धर्मो धर्मस्य प्रभुरचितः ऋषे अपितरो देवा महाभूतानि दातव जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवं योगो ज्ञानं तदा साङ्ख्यं विद्या शिल्पादिकर्म च वेदशास्त्राणि विज्ञानं एतत् सर्वं जनार्दनात् एको विस्मर्महद्भूतं मृतभूतान्यकेशः त्रीन् लोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्यया इमं भगवतो विष्णोर्व्यासेन कीर्तितं पटे चित्येय पुरुषश्रेय प्राप्तं सुखानि च श्वेसरं अजं देवं जगतः प्रभुमव्ययं भजन्ते पुष्कराक्षं नते यान्दिपराभवं नते यान्दिपराभवं नमेति अर्जुनं वाच पद्मपत्रविशालाक्षा पद्मनाभसुरोत्तमा भक्तानामनुरक्ताना त्राता भवजनार्दना श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डवा सोऽहमेकेन श्लोकेन स्तुति एव न संशयः स्तुति एव न संशयो ॐ नमेति व्यासं वाच वासनात् वासुदेवस्य वासितं भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते त्रिवासुदेव नमोऽस्तु त ॐ नमेति पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकं पठ्यते पण्डितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो ईश्वरं वाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनामतत्तुल्यं रामनामवरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनामतत्तुल्यं रामनामवरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनामतत्तुल्यं रामनामवरानने श्रीरामनामवरानन ॐ नमेति ब्रह्मं वाच नमोऽस्तनन्ताय सहस्रमूर्ते सहस्रपादाक्षिशिरोरुबाह्वये सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः त्रिसहस्रकोटियुगधारण ॐ नमेति सञ्जयं वाच यत्र योगेश्वरकृष्णो यत्र बार्धो धनुर्धरः तत्र श्रीविधियो भूति ध्रुवाणीतिर्मतिर्मम श्रीभगवानुवाच अनन्या सिन्धयन्तो मा ये जनः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहो पवित्राणाय साधूना विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे आर्ता विषिन्ना शिथिलार्च भीता घोरेषु च व्याधिषु वर्तमानः सङ्कीर्त्य नारायण शब्दमातृमुक्तदुःखा सुखिनो भवन्तु यदक्षरपदभ्रष्टं मात्राहीनं यद्भवेत् तत्सर्वं क्षमतां देवा नारायण नमोऽस्तु ते विसर्गबिन्दुमात्रेण पदपापाक्षराणि च योणानि चातिरिक्तानि क्षमस्वं पुरुषोत्तमम् कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतिस्वभावात् करोमि यज्ञ सकलं परस्मै नारायणायेति समर्पयामि श्रीमन्नारायणायेति समर्पयामि विष्णुसहस्रनामस्तोत्रं सम्पूर्णं మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి రెగ్యులర్ నోటిఫికేషన్స్ కోసం బెల్ బటన్ని
ప్రెస్ చేయండి.